अस्मदादीनाम् अन्येषां तस्मिन् तस्मिन् तत्र च पुनश्च अस्मदादीनाम् अन्येषां तस्मिन् तस्मिन् तत्र च पुनश्च सततार्जयननिष्ठा पराणां दृढव्रतीनां यतीनां वनवासिनां गतिरिह स्मर्तुं का जगत्यां परा स्थितिरियं का विष्णुसेवा पुनश्च अस्मदादीनां अन्येषां तस्मिन् तस्मिन् तत्र च पुनश्च अस्मदादीनां अन्येषां तस्मिन् तस्मिन् तत्र च पुनश्च मोहिनाम् अत्यन्त मुष्कराणां गुणग्राहिणां भुवनैक कठिनानां देह संक्षालना विदेशको वा सदा श्रीहरि स्मरण विशेषः पुनश्च अस्मदादीनां अन्येषां तस्मिन् तस्मिन् तत्र च पुनश्च अस्मदादीनां अन्येषां तस्मिन् तस्मिन् तत्र च पुनश्च किं कुर्वाण दुःखित जीविनां पंकिल मनोभय भ्रांतानां शंकां निरुरुति सरसाका श्री वेंकटाचलपते रुनुतिः पुनश्च अस्मदादीनां अन्येषां तस्मिन् तस्मिन् तत्र च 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 पुनश्च